पेज् नम्बर् 202. सः पठतु, सः वदतु, सः लिखतु, सः पश्यतु, सः गच्छतु, सः हसतु. तौ पठतां, तौ वदतां, तौ लिखतां, तौ पश्यतां, तौ गच्छतां, तौ हसतां. ते पठन्तु, ते वदन्तु, ते लिखन्तु, ते पश्यन्तु, ते गच्छन्तु, ते हसन्तु. त्वं पठ, त्वं लिख, त्वं पश्य, त्वं गच्छ, त्वं हस, त्वं वद. युवां पठतं, युवां लिखतं, युवां पश्यतं, युवां गच्छतं, युवां हसतं, युवां वदतं. यूयं पठत, यूयं लिखत, यूयं पश्यत, यूयं गच्छत, यूयं हसत, यूयं वदत. अहं पठामि, अहं लिखामि, अहं वदामि, अहं पश्यामि, अहं हसामि. आवां पठाव, आवां लिखाव, आवां वदाव, आवां पश्याव, आवां हसाव. वयं पठाम, वयं लिखाम, वयं वदाम, वयं पश्याम, वयं हसाम. ॐ तत्सत्.